शनिदेव अष्टोत्तरशतनामावळि ॐ शनिश्चराय नमः ॐ शान्ताय नमः ॐ सर्वाभीष्टप्रदायिने नमः ॐ शरण्याय नमः ॐ वरेण्याय नमः ॐ सर्वेशाय नमः ॐ सौम्याय नमः ॐ सुरवन्द्याय नमः ॐ सुरलोकविहारिणे नमः ॐ सुकासनोपविष्टाय नमः ॐ सुन्दराय नमः ॐ घनाय नमः ॐ घनरूपाय नमः ॐ घनाभरणधारिणी नमः ॐ घनसाविलेपाय नमः ॐ कद्योताय नमः ॐ मन्दाय नमः ॐ मन्दचेष्टाय नमः ॐ महनीयगुणात्मने नमः ॐ मर्त्युपावनपदाय नमः ॐ महेशाय नमः ॐ छायापुत्राय नमः ॐ शर्वाय नमः ॐ शतदूणीरधारिणी नमः ॐ चरस्तिरस्वभावाय नमः ॐ अचञ्चलाय नमः ॐ नीलवर्णाय नमः ॐ नित्याय नमः ॐ नीलाञ्जननिभाय नमः ॐ नीलाम्बरविभूषणाय नमः ॐ निश्चलाय नमः ॐ वेद्याय नमः ॐ विधिरूपाय नमः ॐ विरोधाधारभूमय नमः ॐ भेदास्पदस्वभावाय नमः ॐ वज्रदेहाय नमः ॐ वैराग्यदाय नमः ॐ वीराय नमः ॐ वीतरोगभयाय नमः विपत्परम्परेशाय नमः ॐ विश्ववन्द्याय नमः ॐ गृद्वाहाय नमः घूडाय नमः ॐ कूर्माङ्गाय नमः ॐ कुठूपिणी नमः ॐ कुत्सिताय नमः ॐ गुणाढ्याय नमः ॐ गोचराय नमः ॐ अविद्यामूलनाशाय नमः ॐ विद्याविद्यास्वरूपिणे नमः आयुष्यकारणाय नमः ॐ आपदुद्धुत्रे नमः ॐ विष्णुभक्ताय नमः ॐ वशिने नमः ॐ विविदागमवेदिने नमः ॐ विधिस्तुत्याय नमः ॐ वन्द्याय नमः ॐ विरूपाक्षाय नमः ॐ वरिष्ठाय नमः ॐ गरिष्ठाय नमः ॐ वज्राकुशधराय नमः ॐ वरदाभयहस्ताय नमः ॐ वामनाय नमः ॐ ज्येष्ठापत्नीसमेताय नमः ॐ श्रेष्ठाय नमः ॐ वितभाषिणे नमः कष्टो घनशकर्त्रे नमः ॐ पुष्टिदाय नमः ओम स्तुत्याय नमः ओम स्तोत्र गम्याय नमः ओम भक्ति वश्याय नमः ओम भानवे नमः ओम भानुपुत्राय नमः ओम भव्याय नमः ओम पावनाय धनुर्मण्डलसंस्थाय नमः ॐ धनदाय नमः ॐ धनुष्यक्ते नमः ॐ तनुप्रकाशदेहाय नमः ॐ तामसाय नमः ॐ अशेषजनवन्द्याय नमः ॐ विशेषफलदायिने नमः ॐ वशीकृतजनेशाय नमः ॐ पशूनां पतये नमः ॐ केचराय नमः ॐ कदेशाय नमः ॐ घननीलाम्बराय नमः ॐ काठिन्यमानसाय नमः ॐ आर्यगणस्तुत्याय नमः ॐ नीलचत्राय नमः ॐ नित्याय नमः ॐ निर्गुणाय नमः ॐ गुणात्मने नमः ॐ निरामयाय नमः ॐ निन्द्याय नमः ॐ वन्दनीयाय नमः ॐ धीराय नमः ॐ दिव्यदेहाय नमः ॐ दीनार्तिहणराय नमः ॐ दैन्यनाशकराय नमः ॐ आर्यजनगण्याय नमः ॐ क्रूराय नमः ॐ क्रूरचेष्टाय नमः ॐ कामक्रोधकराय नमः ॐ कलत्रपुत्रशत्रुत्वकारणाय नमः ॐ परिपोषितभक्ताय नमः ॐ परभीतिहराय नमः ॐ भक्तसङ्गमनोभीष्टफलदाय नमः इति शनि अष्टोत्तरशतनामावलिसम्पूर्णं नमस्ते